श्रीनवग्रहमङ्गलस्तोत्रम् भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा शुक्रार्कीतुरिपो कलिङ्गविषये शोग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनायाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्त्रप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्विषुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समिद्धुर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रः स्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन्
प्राप्नोत्यभीष्टं महत। श्री शनि वज्र पंजर कवच विनियोगः। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुभ छन्दः। श्री शनैश्चरो देवता। श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चर प्रीतिकरं सर्व सौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपञ्चमुखी हनुमत पञ्चरत्न। श्रीरामपादसरसीरुह भृङ्गराज। संसारवार्धिपतितोद्धरणावतार। दोसाध्यराज्यधनयोषिदब्रबुद्धे। पञ्चाननेश मम देहि करावलम्बम्। आप्रातरात्रिशकुनाथ निकेतनाली। सञ्चारकृत्य पटुपादयुगस्य नित्यम्। मानाथ सेवि जनसङ्गमनिष्कृतं नः। पञ्चाननेश मम देहि करावलम्बम्। षड्वर्गवैरि सुखकृद् भव दुर्गुहाया। मज्ञानगाढतिमिराति भयप्रदायाम्। कर्मानिलेन विनिवेशित देहधर्तुः। पञ्चाननेश मम देहि करावलम्बम्। सच्छास्त्रवार्धि परिमज्जन शुद्धचित्ता। श्वतपादपद्मपरिचिन्तनमोदसान्द्राः। पश्यन्ति नो विषदूषितमानसं माम्। पञ्चाननेश मम देहि करावलम्बम्। पञ्चेन्द्रियार्जितमहाखिलपापकर्मा। शक्तो न भोक्तुमिव दीनजनो दयालो। अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः। पञ्चाननेश मम देहि करावलम्बम्। इत्थं शुभं भजक वेङ्कटपण्डितेन। पञ्चाननस्य रचितं खलु पञ्चरत्नम्। यः पापठेति सततं परिशुद्धभक्त्या। सन्तुष्टिमेति भगवान् अखिलेष्टदायी। भास्वान् काश्यपगोत्रजो ऋणरुचिः। सिंहाधिपोर्कः समित। षट्त्रिस्थो दशमः शुभो गुरुशशी।
शोणिजमित्रं सदा शुक्रार्कीतुरिपो कलिङ्गविषये शोऽग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनायाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्त्रप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्विषुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समिद्धुर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रः स्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत श्रीशनिवज्रपञ्जरकवचं विनियोगः ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्रीशनैश्चरो देवता
श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमऋषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपञ्चमुखी हनुमत पञ्चरत्न श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितोद्धरणावतार। दोसाध्यराज्यधनयोषिदब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम्। आप्रातरात्रिशकुनाथ निकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम्। मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम्। षड्वर्गवैरि सुखकृद भव दुर्गुहाया मज्ञानगाढतिमिराति भयप्रदायां। कर्मानिलेन विनिवेशित देहधर्तुः पञ्चाननेश मम देहि करावलम्बम्। सच्छास्त्रवार्धिपरिमज्जन शुद्धचित्ता स्वतपादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषदूषितमानसं माम् पञ्चाननेश मम देहि करावलम्बम्। पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो। अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम्। इत्थं शुभं भजक वेङ्कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम्। यः पापठेति सततं परिशुद्धभक्त्या सन्तुष्टिमेति भगवान् अखिलेष्टदायी। भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोऽर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशी शोणिजमित्रं सदा। शुक्रार्कीतुरिपो कलिङ्गविषये शोऽग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्।
चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनायाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्त्रप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः द्योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्विषुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समिद्धुर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रः स्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादि त्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत श्रीशनिवज्रपञ्जरकवचं विनियोगः ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप्-छन्दः श्रीशनैश्चरो देवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः
सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मा द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपञ्चमुखी हनुमत पञ्चरत्न श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितोद्धरणावतार। दोःसाध्यराज्यधनयोषिदभ्रबुद्धे पञ्चाननेश मम देहि करावलम्बम्। आप्रातरात्रिशकुनाथ निकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम्। मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम्। षड्वर्गवैरि सुखकृद भव दुर्गुहाया मज्ञानगाढतिमिराति भयप्रदायां। कर्मानिलेन विनिवेशित देहधर्तुः पञ्चाननेश मम देहि करावलम्बम्। सच्छास्त्रवार्धि परिमज्जन शुद्धचित्ता स्वतपादपद्मपरिचिन्तनमोदसान्द्राः। पश्यन्ति नो विषदूषितमानसं माम् पञ्चाननेश मम देहि करावलम्बम्। पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो। अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम्। इत्थं शुभं भजक वेङ्कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम्। यः पापठेति सततं परिशुद्धभक्त्या सन्तुष्टिमेति भगवान् अखिलेष्टदायी। भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोऽर्कः समित। षट्त्रिस्थो दशमः शुभो गुरुशशी शोणिजमित्रं सदा। शुक्रार्कीतुरिपो कलिङ्गविषये शोऽग्नीश्वरौ देवते। मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनायाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्त्र
सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपामार्गोत्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्य सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्विषुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समिद्धुर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रः स्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत श्रीशनिवज्रपञ्जरकवचं विनियोगः ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् श्रीशनैश्चरो देवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं
वज्रपंजर संज्ञकं शनैश्चर प्रीतिकरं सर्व सौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनंदनः, नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः, नासां वैवस्वतः पातु मुखं मे भास्करः सदा, स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः, स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः, वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा, नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा, ऊरो ममान्तकः पातु यमो जानुयुगं तथा, पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः, न तस्य जायते पीडा प्रीतो भवति सूर्यजः, व्ययजन्मा द्वितीयस्थो मृत्युस्थानगतोऽपि वा, कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे, कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा, द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा, जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपञ्चमुखी हनुमत पञ्चरत्न, श्रीरामपादसरसीरुह भृङ्गराज, संसारवार्धिपतितोद्धरणावतार, दोसाध्यराज्य धनयोषिदभ्रबुद्धे, पंचाननेश मम देहि करावलम्बम्। आप्रातरात्रिशकुनाथ निकेतनाली, संचारकृत्य पटुपादयुगस्य नित्यम्, मानाथ सेवि जनसङ्गमनिष्कृतं नः, पंचाननेश मम देहि करावलम्बम्। षड्वर्गवैरि सुखकृद् भव दुर्गुहाया, मज्ञानगाढतिमिराति भयप्रदायां, कर्मानिलेन विनिवेशित देहधर्तुः, पंचाननेश मम देहि करावलम्बम्। सच्छास्त्रवार्धि परिमज्जन शुद्धचित्ता, स्वतपादपद्म परिचिन्तन मोदसान्द्राः, पश्यन्ति नो विषदूषितमानसं मां, पंचाननेश मम देहि करावलम्बम्। पंचेन्द्रियार्जितमहाखिल पापकर्मा, शक्तो न भोक्तुमिव दीनजनो दयालो, अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः, पंचाननेश मम देहि करावलम्बम्। इत्थं शुभं भजक वेङ्कटपण्डितेन, पंचाननस्य रचितं खलु पञ्चरत्नं, यः पापठेति सततं परिशुद्धभक्त्या, सन्तुष्टिमेति भगवान् अखिलेष्टदायी। भास्वान् काश्यपगोत्रजो ऋणरुचिः, सिंहाधिपोऽर्कः समित, षट्त्रिस्थो दशमः शुभो गुरुशशी, शोणिजमित्रं सदा। शुक्रार्कीतुरिपो कलिङ्गविषये, शोऽग्नीश्वरौ देवते, मध्ये वर्तुलपूर्वदिङ्मुख इनः, कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः, स्वच्छोत्रिगोत्रोद्भवो, वहनायाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्त्रप्ताग्निदशाद्यगः शुभफलो, नारिर्बुधार्कप्रियः, स्यातां यामुनदेशपर्णसमिधः, कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः,
द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपामार्गोत्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्विषुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समिद्दुर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रः स्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत श्रीशनिवज्रपञ्जरकवचं विनियोगः ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्रीशनैश्चरो देवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्व सौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः
नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मा द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीपञ्चमुखी हनुमत पञ्चरत्न श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितोद्धरणावतार दोसाध्यराज्यधनयोषिददभ्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथ निकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरि सुखकृद भव दुर्गुहाया मज्ञानगाढतिमिराति भयप्रदायाम् कर्मानिलेन विनिवेशित देहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धि परिमज्जन शुद्धचित्ता स्वतपादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भजक वेङ्कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठेति सततं परिशुद्धभक्त्या सन्तुष्टिमेति भगवान् अखिलेष्टदायी भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशी शोणिजमित्रं सदा शुक्रार्कीतुरिपो कलिङ्गविषये शोऽग्नीश्वरौ देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनायाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्त्रप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः पिधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते
भारद्वाज कुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपामार्गोत्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुगमपतिर्दशाष्टमच्युतः क्षणनेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्विषुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समिद्दुर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रः स्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादि त्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत श्रीशनिवज्रपञ्जरकवचं विनियोगः ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् श्रीशनैश्चरो देवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्व सौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः
वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमा द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजनमस्थ दोषान्नाशयते सदा जन्मलग्नास्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीपञ्चमुखी हनुमत पञ्चरत्न श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितोद्धरणावतार दोसाध्यराज्यधनयोषिददभ्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथ निकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरि सुखकृद भव दुर्गुहाया मज्ञानगाढतिमिराति भयप्रदायाम् कर्मानिलेन विनिवेशित देहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धि परिमज्जन शुद्धचित्ता स्वतपादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषदूषितमानसं माम् पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भजक वेङ्कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठेति सततं परिशुद्धभक्त्या सन्तुष्टिमेति भगवान् अखिलेष्टदायी।